ॐ श्रीगणेशाय नमः। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगविरध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुताः स्तुनुवन्ति देव्यै सवै वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगा। ध्यानावस्थितततगतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुषुरासुरगणा देवाय तस्मै नमः। ॐ नमो भगवते वासुदेवाय। ओम परमात्मने नमः। ओम नमो भगवते वासुदेवाय। भारतीय संस्कृति के गौरव ग्रंथ श्रीमद् भगवत गीता की महिमा विश्वविख्यात है। गीता जी के एक एक वर्ण में ईश्वर तत्व निहित है, क्योंकि शास्त्र कहते हैं सदैव ब्रह्म शब्द ही ब्रह्म स्वरूप है। श्रीमद् भगवत गीता के प्रथम अध्याय में युद्धाकांक्षा से कौरवों पांडवों के सभी महारथी एकत्रित हुए। सभी स्वजनों को देखकर अर्जुन द्रवित होकर भगवान श्री कृष्ण से सुख समृद्धि की निसारता का वर्णन किया। तब भगवान ने अर्जुन को विषाद से मुक्त करने के लिए ज्ञान प्रदान किया। इसलिए इस अध्याय को विषाद योग के नाम से जाना जाता है। ओम परमात्मने नमः। श्रीमद्भगवद्गीता अथ प्रथमोऽध्यायः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किं कुर्वत संजयो। संजय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत्। पश्यैतां पाण्डुपुत्राणाम् आचार्यं महतीं चमूं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमताम्। अथ शूरा महेश्वासा भीमार्जुनसमायुधि योधानो विराटस्य द्रुपदस्य महारथः। दृष्टकेतुश्चेकितानः काशीराजस्य वीर्यवान् पुरुजित् कुन्तिभोजश्च सव्यश्च नरपुङ्गवः। युधामन्युश्च विक्रान्तो उत्तमौजास्य वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः। अस्माकं तु विशिष्टाये तान्निबोधोदयोत्तमो नायका मम सैन्यस्य संज्ञार्थं तान् ब्रमीमि। भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामः विकर्णश्च शीशौमदत्तिस्तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीविताः नानाशस्त्रपहरणाः सर्वे युद्धविशारदाः। अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं तुदमेतेषां बलं भीमाभिरक्षितम्। अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाविरक्षन्तु भवन्तः सर्व एव हि। तस्य सञ्जनयन्महर्षं कुरुवृद्धा पितामहः सिंहनादं विनद्योच्चैः शङ्खं ददमौ प्रतापवान्। ततः शङ्खस्य भीर्यश्च पणवानकगोमुखाः सहसैवाभ्यहन्य
मन्यन्तो शासवदस्तु मूलो भवतो। ततः श्वेतैर्हयैर्युक्ते महती सन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदद्मतुः। पाञ्चजन्यं हृषीकेशो देवदत्तं धनञ्जयः पौण्ड्रं ददमौ महाशङ्खं भीमकर्मावृकोदरः। अनन्तो विजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ। काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्विकिश्च पराजितः। द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपति सौभद्रश्च महाबाहुः शङ्खान् ददमुः पृथक् पृथक्। सघोषो धातराष्ट्राणां हृदयानि व्यधारयतो नभश्चो पृथिवीं चैव तुमुलो व्यनुनादयन्। अथ व्यवस्थितान् दृष्ट्वा धातराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाति धनुरुद्यम्य पाण्डवः। ऋषिकेशं तदा वाक्यं मिदवाह महीपते। अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युतो। वातदेतान् निरीक्षोऽहं योद्धुकामानवस्थितान्। कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे। योत्स्यमानान् वेक्षेऽहं यायेते दृशमागताः। धातराष्ट्रस्य दुर्बुद्धिर्युद्धे प्रियचिकीर्षवः। संजय उवाच एवमुक्तो ऋषिकेशो गुणाकेशेन भारत। सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम्। भीष्मद्रोणो प्रमुखतः सर्वेषां च महीक्षितान्। उवाच पार्थ पश्यैतान् समवेतान् कुरुनिति। तत्रापश्य स्थितान् पार्थः पितृ पितामहान्। आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखीस्तथा। ससुरान् सुहृदश्चैव सेनयोरुभयोरपि। तान् समीक्ष्य सा कौन्तेयः सर्वान् बन्धूनवस्थितान्। कृपया परयाविष्टो विषीदन्निदमब्रवीत्। अर्जुन उवाच दृष्ट्वै गाण्डीवं स्रंसते हस्तात् त्यक्तैव परिदह्यते। न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः। निमित्तानि च पश्यामि विपरीतानि केशव। न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे। नाकाङ्क्षे विजयं कृष्णो न च राज्यं सुखानि च। किं नो राज्येन गोविन्दो किं भोगैर्जीवितेन वा। येषामर्थे काङ्क्षितं नो राज्यं भोगाः सुखानि च। इमेव स्थिता युद्धे प्राणान् त्यक्त्वा धनानि च। आचार्याः पितरः पुत्रास्तथैव च पितामहाः। मातुलाः श्वशुराः पौत्राः श्यालाः सम्बन्धिनस्तथा। एतान्न हन्तुमिच्छामि घ्नतोऽपि मधुसूदन। अपि त्रैलोक्यराज्यस्य हेतोः किं नु मही कृते। निहत्य धातराष्ट्रान्नः का प्रीतिः स्याज्जनार्दन। पापमेवाश्रयेदस्मात् हत्वैतान् आततायिनः। तस्मान्नारः वयं हन्तुं धातराष्ट्रान् स्वबान्धवान्। स्वजनं हि कथं हत्वा सुखिनः श्याम माधवो। यद्यप्येते न पश्यन्ति
लोभोपहत चेतसः कुलक्षयो कृतं दोषं मित्रदोहे च पातकम् कथं नाश्रेयमस्माभिः पापादस्मान्निवर्तितुं कुलक्षयो कृतं दोषं प्रपश्यद्भिर्जनार्दनो कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृष्णम् अधर्मोऽभिभवत्युतो अधर्माभिभवात् कृष्णौ प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेयो जायते वर्णशङ्करः शङ्करो नरकस्यैव कुलघ्नानां कुलस्य च पतन्ति पितरो हेषां लुप्तपिण्डोदकक्रियाः दोषैरेतैकुलघ्नानां वर्णशङ्करकारकैः उत साध्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत सन्नो कुलधर्माणां मनुष्याणां जनार्दनो नरके नियतं वासो भवतीत्यनुशुश्रुमो अहोवत महत्पापं कर्तुं व्यवसिता वयं यदराज्यो सुखलोभेनो हन्तुं स्वजनमुद्यताः यदि मामप्रतीकारम् असस्रं शस्त्रपाणयः धातराष्ट्रारणे हन्युस्तन्मे चेमतरं भवेत् संजय उवाच एवमुक्त्वार्जुनः सङ्घे रथोपस्थो उपाविशतो विसृज्यो स्वसरं चापं लोकसंविघ्नमानसः ॐ तत्सद् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः सम्पूर्णः। गुरु श्री बालकृष्ण भगवान की जय। ओम श्री गणेशाय नमः। ओम परमात्मने नमः। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगविरध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ॐ परमात्मने नमः। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवत गीता के दूसरे अध्याय में भगवान श्री कृष्ण जी ने मोह ग्रसित अर्जुन को अविनाशी आत्मा का ज्ञान कराने का सतत प्रयास किया है। कर्ता और परिश्रम से मुख मोड़ने वाले अर्जुन को कर्तव्य परायणता के लिए उत्साहित किया है। अर्जुन के अज्ञानता रूपी अंधकार को नष्ट करने के लिए शास्त्रोपदेश देकर सांख्य योग का निरूपण किया है। ओम परमात्मने नमः। अथ द्वितीयोऽध्यायः। संजय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाकस्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुनो क्लैब्यमास्मगमः पार्थो नैतत्तोऽत्यप्यपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठ परन्तप। अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजारः वरिसूदनो।
गुरोन् हत्वा हि महानुभावान् श्रेयो भोक्त्वं भैक्षमपि लोके हत्वार्थकामास्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैतद्विद्मः कतरन्नो गरीयो यद्वा जयेम यदि वा नो जयेयुः यानेव हत्वा न निजीविषामो ते वस्थिताः प्रमुखे धातराष्ट्राः कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यश्रेयः स्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं साधि मां त्वां प्रपन्नम् न हि प्रपश्यामि ममापनुद्यात् यत्शोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमा वसपत्नमृद्धं राज्यं सुराणामपि चाधिपत्यम् सञ्जय उवाच एवमुक्त्वा हृषीकेशं गुणाकेशः परन्तपो नायोऽस्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः तमुवाच हृषीकेशः प्रहसन्निव भारतो सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः श्रीभगवानुवाच अशोच्यानन्वशोचस्त्वं प्रज्ञावादाश्च भाससे गतासु न गतासूश्च नानुशोचन्ति पण्डिताः न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम् देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यति मात्रा स परसास्तु कौन्तेय शीतोष्णो सुखदुःखदाः आगमापायिनो नित्यास्तासि तिक्षस्व भारतो यं हि नाव्यथयन्ते ते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते नासतो विद्यते भावो नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः अविनाशी तु तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहा नित्यस्योक्ताः शरीरिणः अनाशिनो प्रमेयस्य तस्मात् युध्यस्व भारतो यायेनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ नाभिजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचिन् नायं भूत्वा भविता वा न भूयः
अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदाविनाशिनं नित्यं यायेनम् अजमव्ययम् कथं सा पुरुषः पार्थो कथं घातयन्ति हन्तिकम् वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान्यन्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अच्छेद्योऽयं दाह्योऽयम् अक्लद्येवोषोऽस्यैव च नित्यः सर्वगतः स्थाणुः अचलोऽयं सनातनः अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्योऽयम् उच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवोर्मृत्युर्ध्रुवं जन्ममृतस्य च तस्माद् अपरिहार्येऽर्थे न त्वं शोचितुमर्हति अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तो निधनान्येव तत्र का परिदेवता आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवत् वदति तथैव चान्यः आश्चर्यवच्चैनमन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कश्चितो देहि नित्यवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्यो नाविकम्पितुमर्हसि धर्म्याद्धियुद्धात् श्रेयोऽन्यतो क्षत्रियस्य न विद्यते यदृक्षया चोपपन्नं स्वर्गद्वारमुपावृतं सुखिनः क्षत्रियाः पारथ लभन्ते युद्धमीदृशम् अथ चेत्त्वमिमं धर्म्यं संग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्ति चापि भूतानि कथयिष्यन्ति ते व्ययां संभावितस्य चाकीर्ति मरणादतिरिच्यते भयात् रणाद् उपरतं मन्स्यन्ते त्वां महारथाः येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् अवाच्यवादाश्च बहून्
वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम्। हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम्। तस्माद् उत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः। सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि। एषा ते विहिता साङ्ख्ये बुद्धिर्योगे त्विमां शृणु। बुद्ध्या युक्तो यया पार्थो कर्मबन्धं प्रहास्यसि। नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते। स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात्। व्यवसायात्मिका बुद्धिः एकेह कुरु नन्दन। बहुशाखा ह्यनन्ताश्च बुद्धयो व्यवसायिनाम्। यामिमां पुष्पितां वाचं प्रवदन्त्यो विपश्चितः वेदवादरताः पार्थ नान्यदस्तीति वादिनः। कामात्मानः स्वर्गपरा जन्मकर्म फलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति। भोगैश्वर्यप्रसक्तानां तयापहृतचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते। त्रैगुण्यो विषया वेदा निस्त्रैगुण्यो भवार्जुन। निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान्। यावानरथ उशपाने शर्वतः सम्प्लुलोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः। कर्मण्येवाधिकारस्ते मा फलेषु कदाचन। मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्त्वकर्मणि। योगस्थः कुरु कर्माणि संगं त्यक्त्वा धनञ्जय। सिद्ध्यसिद्ध्यो समो भूत्वा समत्वं योग उच्यते। दूरेण ह्यवरं कर्म बुद्धियोगात् धनञ्जय। बुद्धौ शरणमन्विच्छ कृपणाः फलहेतवः। बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते। तस्मात् योगाय युज्यस्व योगः कर्मसु कौशलम्। कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः। जन्मबन्धो विनिर्मुक्ताः पदं गच्छन्ति नामयम्। यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं
श्रोतव्यस्य श्रुतस्य च श्रुतिभिः ते यदा स्थास्यति निश्चला समाधावचला बुद्धिः तदा योगमवाप्स्यसि। अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्तधीः किं प्रभासेतो किमासीतो व्रजेत किम्। श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञः तदोच्यते। दुःखेष्वनुविघ्नमनाः सुखेषु विगतस्पृहः वीतरागो भयक्रोधः स्थितधीरमुनिरुच्यते। यः सर्वत्रानभिस्नेहः तत्तत्तत्प्राप्य शुभाशुभम् नाभिनन्दन्ति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता। यदा संहरते चायं कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता। विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्ज्यं रसोऽप्यस्य परं दृष्ट्वा निवर्तते। यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः। तानि सर्वाणि संयम्य युक्तयासीत मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता। ध्यायतो विषयान् पुंसः सङ्गस्तेषूपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधोऽभिजायते। क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति। रागद्वेषो वियुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति। प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नो चेतसो यासु बुद्धिः पर्यवतिष्ठते। नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिः अशान्तस्य कुतः सुखम्। इन्द्रियाणां हि चरतां यन्मनोनुविधीयते तदस्य हरति प्रज्ञां वायुर्नावमिवाम्भसि। तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता। या निशा सर्वभूतानां तस्यां जागर्ति संयमी
यस्यां जाग्रति भूतानि सा निशा पश्यतो मुनिः। अपूर्णमाणमचलप्रतिष्ठं समुद्रमापः प्रविशन्ति यदवतो तदवत् कामायं प्रविशन्ति सर्वे सा शान्तिमाप्नोति न कामकामी। विहाय कामान्यः सर्वान् पुमाश्चरति निःस्पृहः निर्ममो निरहङ्कारः सा शान्तिम् अधिगच्छति। एष ब्राह्मी स्थितिः पार्थो नैनां प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणमृच्छति। ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सांख्ययोगो नाम द्वितीयोऽध्यायः सम्पूर्णः। बोलो श्री कृष्ण भगवान की जय। ओम श्री गणेशाय नमः। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगविरध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओम परमात्मने नमः। अज्ञान से संतप्त अर्जुन को परमात्मा श्री कृष्ण जी ने इंद्रियों की लिप्तता से मुक्त कराने का प्रयास किया है और सतत क्रियाशीलता का ज्ञान प्रदान करके कर्मयोगी बनने का उपदेश दिया है, क्योंकि कर्म ही मनुष्य का सच्चा साथी है। केवल कर्म ही मानव के अधिकार में है, फल तो ईश्वर अधीन है। इसलिए हे अर्जुन, कर्म करो कर्म। अथ तृतीयोऽध्यायः। अर्जुन उवाच जायसी चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्माणि घोरे मां नियोजयसि केशव। व्यामिश्रयेण वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् दुविधा निष्ठा पुरा प्रोक्ता मया नघो ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम्। न कर्मणामनारम्भान् नैष्कर्म्यं पुरुषोऽश्रुते न च संन्योसनादेवो सिद्धिं समधिगच्छति। न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृतो कार्यते हवसः कर्मो सर्वः प्रकृतिजैर्गुणैः। कर्मेन्द्रियाणि संयम्य या आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। यस्मिन् त्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियैः कर्मयोगो असक्तः स विशिष्यते। नियतं कुरु कर्मत्वं कर्मजायो ह्यकर्मणः शरीरयान्नापि च ते
न प्रसिद्ध्य एककर्मणः यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचरो। सह यज्ञाः प्रजाः सृष्टा पुरोवाच प्रजापतिः अनेन प्रसविष्यध्वम् एवरोत्विष्टकामधुको देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यथो। इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः तैर्दत्तान् प्रदायैभ्यो यो भुङ्क्ते स्तेन एव सः। यज्ञशिष्टासिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वगं पाप ये पचन्त्यात्मकारणात्। अन्नाद्भवति भूतानि पर्जन्यादन्नसम्भवः यज्ञाद्भवति पर्जन्यो यज्ञः कर्मसमुद्भवः। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। एवं प्रवर्तितं चक्रं नानुवर्तयति यः अघायुरिन्द्रियारामो मोघं पार्थ स जीवति। यस्य त्वात्मरतिरेव स्यादात्मतृप्तस्य मानवः आत्मन्येव च सन्तुष्टस्तस्य कार्यं न विद्यते। नैव तस्य कृतेनार्थो नाकृते नेह कश्चन नाचास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः। तस्मादसक्तः सततं कार्यं कर्म समाचरः असक्तो ह्यचरन् कर्म परमाप्नोति पुरुषः। कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेधामेवापि सम्पश्यन् कर्तुमर्हसि। यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते। न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तो मवाप्तव्यं वर्त एव स कर्मणि। यदि हेयं न वर्तेत जातु कर्मण्यतन्द्रितः मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः। कुतसीये द्युरिमे लोका न कुर्यां कर्म चेदहं शङ्करस्य च कर्ता स्याम् उपहन्यामिमाः प्रजाः। सक्ताः कर्मण्यविद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वांस्तथा सक्तस्
चित्कीर्युर्लोकसङ्गहम् नाबुद्धिभेदं जनयेत् अज्ञानां कर्मसङ्गिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारो विमूढात्मा कर्ताहमिति मन्यते। तत्त्ववित्तु महाबाहो गुणकर्मविभागयोः गुणागुणेषु वर्तन्तो इति मत्वा न सज्जते। प्रकृतेर्गुणसम्मूढाः सञ्जन्ते गुणकर्मसु तान् कृष्णो विदो मन्दान् कृष्णभिन्नो विचालयेत्। मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरा। एमे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः। एत्वे तदभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढास्तान् विद्धि नष्टान् चेतसः। सदृशं चेष्टतो स्वस्याः प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति। इन्द्रियस्येन्द्रियस्यारथे रागदेशां व्यवस्थितौ तयोर्नवशमागच्छेत्तौ यस्य परिपन्थिनौ। श्रेयान् स्वधर्मो विगुणः परधर्मान् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः। अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पूरुषः अनिच्छन्नपि वार्ष्णेयो बलादिविनियोजितः। श्रीभगवानुवाच काम एष क्रोध एष रजो गुणसमुद्भवः महासनो महापाप्मा विद्येनोमिह वैरिणम्। धूमेना प्रियते वह्निर्यथादर्शो मलेन च यथोत्वेनावृतो गर्भः तथा तेनेदमावृतम्। आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च। इन्द्रियाणि मनोबुद्धि स्याधिष्ठानमुच्यते एतैर्विमोहयत्येषो ज्ञानमावृत्य देहिनम्। तस्मात् त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ पाप्मानं प्रजहिहेनं ज्ञानविज्ञाननाशनम्। इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिर्
यो बुद्धेः परतस्तु सः। एवं बुद्धे परं बुद्ध्वा संस्तम्भ्याध्यात्ममात्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम्। ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः सम्पूर्णः। बोलो श्री बालकृष्ण भगवान की जय। ओम श्री गणेशाय नमः। ओम परमात्मने नमः। सशङ्खचक्रं सगरीटकुण्डलं सपेतवस्त्रं सरसेर्भेक्षणं सहारवक्षस्थलकौस्तुभश्रियं नमामि विष्णुं शिरसा चतुर्भुजं। यं ब्रह्मा वरुणेन्द्ररुद्रमरुता स्तुवन्ति देव्यै सवै वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगा। ध्यानावस्थितगतेन मनसा वस्यन्ति यं योगिनो यस्यान्तं न विदुषुरासुरगणा देवाय तस्मै नमः। ॐ परमात्मने नमः। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवत गीता के चतुर्थ अध्याय में भगवान कृष्ण ने कहा है, ज्ञान ही मुक्ति को प्रदान करता है। विविध प्रकार से श्री कृष्ण भगवान ने अर्जुन के संशयों को दूर करने का प्रयत्न किया है। कर्म की उपादेयता को बताया है, क्योंकि ज्ञान रूपी नौका से सभी जीव भवसागर से तर जाते हैं। वेद भी ज्ञान के द्वारा ही मुक्ति का मार्ग बताते हैं। अथ चतुर्थोऽध्यायः। श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययं विवस्वान् मनवे प्राह मनुरिक्ष्वाकवे ब्रवीत्। एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः साकाले नेह महता योगो नष्टः परन्तपो। सा एवायं मया तेद्यो योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं हेतदुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्जानीयाम् त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन नान्यहं वेद सर्वाणि न त्वं वेत्स परन्तप। अजोऽपि सन्नवव्यात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वमधिष्ठाय सम्भवाम्यात्ममायया। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे।
जन्मकर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैतमामेति सोऽर्जुनो। वीतरागो भयक्रोधा मन्मया मामुषाश्रिताः बहवो ज्ञानतपसा पूता मदभावमागताः। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम् मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रं हि मानुषो लोके सिद्धेर्भवति कर्मजा। चातुर्वर्ण्यं मया सृष्ट्यं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्यकर्तारमव्ययम्। न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां यो विजानाति कर्मभिर्नाश बध्यते। एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतम्। किं कर्म किम् अकरमेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यद्ज्ञात्वा मोक्ष्यसे शुभात्। कर्मणो ह्यपि बोधव्यं च विकर्मणः अकर्मणश्च बोधव्यं गहना कर्मणो गतिः। कर्मण्यो कर्म यः पश्येत् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृष्णकर्मकृतो। यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुधाः। त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः। निराशीर्यत चित्तात्मा त्यक्तसर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम्। यच्छ्रिद्लाभावसन्तुष्टो द्वन्द्वातीतो विमत्सरः समः सिद्धावसिद्धौ च कृत्वापि न निबध्यते। गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते। ब्रह्मार्पणं ब्रह्महविर्ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैवोतेन गन्तव्यं ब्रह्मकर्मसमाधिना। दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञावपारे यज्ञं यज्ञेनैवोपजुह्यति।
श्रोत्रादीनीन्द्रियाण्यन्ये संयमाग्निषजुह्वति शब्दादीन् विनयानन्यो इन्द्रियाग्निषजुह्वति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञास्तपोयज्ञा योगयज्ञास्तथा परे स्वाध्यायज्ञातनयज्ञाश्च यतयः संसितव्रताः अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति सर्वेऽप्येते यज्ञविदो यज्ञक्षपितकल्मषाः यज्ञशिष्टामृतभुजो यान्ति ब्रह्म सनातनं नायं लोकोऽस्त्यञ्जज्ञस्य कुतोऽन्यः कुरुषत्तमो एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे कर्मजान् विद्धितान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसि श्रेयान् द्रव्यमया यज्ञान् ज्ञानयज्ञः परन्तपो सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यद् ज्ञात्वा न पुनरमोहम् एवं यास्यसि पाण्डव येन भूतान्यशेषेण द्रक्ष्यस्यात्मन्यथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्रभेनैव व्रजिनं सन्तरिष्यसि यथैधांसि समिद्धोऽग्निर्भस्मसात् कुरुतेऽर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रम् इह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा पराशान्तिम् अचिरेणाधिगच्छति अज्ञश्चाश्रद्धधानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति नापरो नासुखं संशयात्मनः योगसन्न्यस्तकर्माणं ज्ञानसञ्छिन्नसंशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जयो तस्माद् अज्ञानसम्भूतं प्रस्थं ज्ञानासीनात्मनः चित्वैनं संशयं योगम् आत्तिष्ठोत्तिष्ठ भारतो ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे
ज्ञानकर्मसन्न्यासयोगो नाम चतुर्थोऽध्यायः सम्पूर्णः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। बोलो श्री कृष्ण भगवान की जय। आप बोलोगे। ओम श्री गणेशाय नमः। ओम परमात्मने नमः। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगविरधानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ओम परमात्मने नमः। श्रीमद् भगवत गीता के 5वें अध्याय में निष्काम कर्म योग अर्थात समत बुद्धि से भगवान का काम करना। हे अर्जुन, जीव मात्र में भगवत भाव आते ही मोक्ष के द्वार खुल जाते हैं। सर्वत्र ईश्वर ही ईश्वर दृष्टिगोचर होता है। ईश्वरमय दृष्टि ही मानव को नारायणत्व प्रदान करती है। अतः हे अर्जुन, कर्तापन का त्याग करके कर्तव्य का पालन करो। ओम परमात्मने नमः। अथ पंचमोऽध्यायः। अर्जुन उवाच संन्यासं कर्मणां कृष्णो पुनर्योगं न संससि यश्रेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। श्रीभगवानुवाच संन्यासः कर्मयोगश्च निःश्रेयस्करावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते। श्रेयः सः नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। साङ्ख्ययोगौ पृथग्बालाः प्रवदन्ति च पण्डिताः एकमप्यास्थितः सम्यग् उभयोर्विन्दते फलम्। यत् साङ्ख्यैः प्राप्यते स्थानं तद्योगैरपि गम्यते। एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति। संन्यासस्तु महाबाहो दुःखमाप्नुमयो गतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा यतेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते। नैव किञ्चित् करोमीति युक्तो मन्येत तद्भवितो पश्यन् शृण्वन् स्पृशन् जिघ्रन् श्रवणन् गच्छन् स्वपन् श्वसन् प्रत्नपन् विसृजन् गृह्णन् उन्मिन्सन्निरंसन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याभाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्भसा। कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये। युक्तः कर्मफलं त्यक्त्वा शान्तिम् आप्नोति नैष्ठिकीम्
अयुक्तः कामकारिणो फले शक्तो निबध्यति। सर्वकर्माणि मनसा सन्न्यास्यास्ते सुखं वसि। नवद्वारे पुरे देहि नैव कुर्वन्न कारयन्। न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः। न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते। न दत्ते कस्यचित् पापं न चैव सुकृतं विभुः। अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः। ज्ञानेन तु तदज्ञानं येषां नाशितमात्मनः। तेषामादित्यवज्ञानं प्रकाशयति तत्परम्। तद्बुद्धिस्तदात्मानस्तन्निष्ठा तत्परायणाः गच्छन्त्यो पुनरावृत्तिं ज्ञाननिर्भूतकल्मषाः। विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिनि शुचिचैव स्वपाके च पंडिताः समदर्शिनः। इहैव तैर्जितः सर्गो येषां साम्ये स्थितं मनः। निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः। न प्रहृष्येत् प्रियं प्राप्य नोद्विजेत् प्राप्य च प्रियं। स्थिरबुद्धिरसम्मूढो ब्रह्मविद् ब्रह्मणि स्थितः। बाह्यसपरसे स्वशक्तात्मा विन्दत्यात्मनि यत्सुखं। सा ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते। ये हि संस्पर्शजा भोगा दुःखयोनय एव ते। आद्यन्तवन्तः कौन्तेयो नातेषु रमते बुधः। शक्नोति हैव यः सोढुं प्राक्शरीरविमोक्षणात्। कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः। योऽन्तः सुखोऽन्तरात्मात्मामः तथान्तरज्योतिरेव यः। स योगी ब्रह्मनिर्माणं ब्रह्मभूतोऽधिगच्छति। लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः। छिन्नद्वैधा यथात्मानः सर्वभूतहिते रताः। कामक्रोधो वियुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनाम्। स्पर्शान् कृत्वा बहिर्बाह्याश्चक्षुश्चैवान्तरे भ्रुवोः। प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ। यतेन्द्रियमनोबुद्धिर्मुनिमोक्षयपरायणः। विगतेच्छाभयक्रोधो या सदा मुक्त एव सः। भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं। सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति। ॐ तत्सद् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे
कर्मसन्न्यासयोगो नाम पंचमोऽध्यायः सम्पूर्णः। बोलो श्री कृष्ण भगवान की जय। ओम श्री गणेशाय नमः। ओम परमात्मने नमः। ओम शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगविरध्यानगम्यं वन्दे विष्णुं भोहैहरं सर्वलोकैकनाथम्। ओम परमात्मने नमः। श्रीमद् भगवत गीता के छठे अध्याय में आत्म संयम योग का वर्णन किया गया है। चलायमान मन की एकाग्रता ही योग का ध्येय है। इंद्रियों को त्यागाभ्यास द्वारा शनै शनै निर्लिप्त बनाना ही उद्देश्य है। अतः अंतःकरण की शुद्धता ही मानव को आत्म संयमी बनाती है। इसलिए योगी सभी में श्रेष्ठ माना जाता है। आत्म संयमी ही सच्चा यह ज्ञान प्राप्त करता है। अतः हे अर्जुन, संयम से कर्तव्य पथ पर बढ़ो। ओम हरये नमः। अथ षष्ठोऽध्यायः। श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः सा सन्न्यासी च योगी च न निरग्निर्न चाक्रियः। यं सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डव। न ह्यसन्न्यस्तसङ्कल्पो योगी भवति कश्चनो। आरुरुक्षोर्मुनेर्योगं कर्मं कारणमुच्यते। योगारूढस्य तस्यैव समः कारणमुच्यते। यदा हीनेन्द्रियार्थेषु न कर्मस्वनुसज्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते। उद्धरेदात्मनात्मानं नात्मानमवसादयेत्। आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः। बन्धुरात्मा मनस्तस्य येनात्मैवात्मना जितः। अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवतो। जितात्मनः प्रशान्तस्य परमात्मा समाहितः। शीतोष्णो सुखदुःखेषु तथा मानापमानयोः। ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः। युक्तयुक्त्युच्यते योगी समलोष्टास्मकाश्चनः। सुहृन्मित्रार्युदासीनम् अभ्यस्थो द्वेषबन्धुषु। साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते। योगी युञ्जीत सततम् आत्मानं रहसि स्थितः। एकाकी यदचित्तात्मा निराशीरपरिग्रहः। शुचौ देशे तस्यैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः। उपविश्यासने युञ्जान् योगमात्मविशुद्धये। समं कायशिरोग्रीवं धारयन्नोचलं स्थिरः।
सम्प्रेक्ष्यो नासिकाग्रं स्वं दिशश्चानवलोकयन् प्रशान्तात्मा विगतर्भिर्ब्रह्मचारिव्रते स्थितः मनः संयम्य मच्चित्तो युक्तयासीत मत्परः युञ्जन्नेवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाणपरमां मतसंस्थामधिगच्छति नात्यस्न ततस्तु योगेष्टि न चैकान्तमनस्नतः न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुनो युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनेतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यो युक्त इत्युच्यते तदा यदा दीपो निवातस्थो नेङ्गते सोपमा स्मृता योगिनो यत् चित्तस्य युञ्जतो योगमात्मनः यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखमात्यन्तिकं यत्तत् बुद्धिग्राह्यमतेन्द्रियं वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेनो गुरुणापि विचाल्यते न विद्या दुःखसंयोगो वियोगं योगसङ्गितं सा निश्चयेन योक्तव्यो योगो निर्विण्यचेतसा संकल्पो प्रभवान् कामास् त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियग्रामं विनियम्य शमन्ततः शनैः शनैरुपरमेद बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो नियम्यैतदो आत्मन्येव वसंनयेत् प्रशान्तमनसं ह्येनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषम् युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः सुखेनो ब्रह्मसंस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शिनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि सा योगी मयि वर्तते आत्मौपम्येन सर्वत्र समं पश्यति योऽर्जुनो सुखं वा यदि वा दुःखं स
सा योगी परमो मतः। अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वा स्थितिं स्थिराम्। चञ्चलं हि मनः कृष्णो प्रमाथि बलवदृढम् तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम्। श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते। असंशयात्मना योगो दुष्प्राप्यो इति मे मतिः वस्यात्मना तु यतता शक्यो वाप्तुमुपायतः। अर्जुन उवाच अयति हि श्रद्धयोपेतो योगाचलितमानसः अप्राप्यो योगसंसिद्धिं कां गतिं कृष्ण गच्छति। कच्चिन्नो भयविभ्रष्टश्छिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथिः। एतन्मे संशयं कृष्णो चेत्तुमर्हस्य शेषतः त्वदन्यः संशयस्यास्यो चेतानायुपपद्यते। श्रीभगवानुवाच पार्थ नैवेह नामुत्रो विनाशस्तस्य विद्यते न हि कल्याणकृत कश्चित् दुर्गतिं तात गच्छति। प्राप्य पुण्यकृतां लोकान् उषित्वा शाश्वती समाः शुचीनां श्रीमतां गेहे योगभ्रष्टोऽभिजायते। अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशम्। तत्र तं बुद्धिसंयोगं लभते पार्वदेहिकं यतते च ततो भूयः संसिद्धौ कुरु नन्दन। पूर्वाभ्यासेन तेनैव क्रियते ह्यवसोऽपि सः जिज्ञासुरपि योगस्य शवदब्रह्माति वर्तते। प्रयत्नाद्यतमानस्तु योगी संशुद्ध किल विशः अनेको जन्म संसिद्धिः ततो याति परां गतिम्। तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्माद् योगी भवार्जुनो। योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्ततमो मतः। ॐ तत्सद् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः सम्पूर्णम्।
बोलो श्री बाल कृष्ण भगवान की जय। ओम श्री गणेशाय नमः। ओम हरये नमः। शशङ्खचक्रं चकरीटकुण्डलं च पीतवस्त्रं सरसेरुहेक्षणं सहारवक्षस्थलगौ शुभश्रियं नमामि विष्णुं शिरसा चतुर्भुजम्। ॐ परमात्मने नमः। श्रीमद् भागवत गीता के 7वें अध्याय में ज्ञान विज्ञान योग का वर्णन करते हुए श्री कृष्ण ने अर्जुन से कहा, प्रभु माया की महानता का ज्ञान होना ही तत्व ज्ञान है। भक्तों की श्रेणियों में निष्काम भक्ति करने वाला ही श्रेष्ठ माना जाता है। द्वंद्व भाव से मुक्त होना ही ज्ञान योग है। ज्ञान से ही विशेष ज्ञान की खोज तथा ईश्वर की प्राप्ति संभव है। अतः वैज्ञानिक निष्ठापरक ज्ञान से ही अर्जुन तुम्हें शांति प्रदान होगी, तुम ज्ञान तत्व को समझ सकोगे। ओम हरये नमः। ओम नमो भगवते वासुदेवाय। अथ सप्तमोऽध्यायः। श्रीभगवानुवाच मय्यासक्तमनः पार्थो योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु। ज्ञानं तेऽहं सविज्ञानम् इदं वक्ष्याम्यशेषतः यद् ज्ञात्वा नेह भूतोऽन्यन् ज्ञातव्यमवशिष्यति। मनुष्याणां सहस्रेषु कश्चिद्यदति सिद्धये यत्तथामविसिद्धानां कञ्चिन्मां वेत्ति तत्त्वतः। भूमिरापो नलो वायुः खं वायो बुद्धिरेव च अहङ्कारो इतीयं मे भिन्ना प्रकृतिरष्टधा। अपरेयमितस्तन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो येदं धार्यते जगतो। एतद्योनीनि भूतानि सर्वाण्येत्युपधारय अहं कृष्णस्य जगतः प्रभवः प्रज्ञयस्तथा। मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोतं सूत्रे गणिगणा इव। रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः। प्रणवः सर्ववेदेषु शब्दः के पौरुषं नृषु। पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ। जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु। बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं। बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम्। बलं बलवतां चाहं कामरागविवर्जितं। धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभो। ये चैव सात्विका भावा राजसास्तामसाश्च ये मत्त एवेति तान् विद्धि न त्वं तेषु ते मयि। त्रिभिर्गुणमयैर्भावै प्रेभिः सर्वमिदं जगत्। मोहितं नाभिजानाति मासेभ्यः परमव्ययम्। दैवी हेषा गुणमयी मम माया दुरत्यया। मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते। न मां दुष्कृतिनो मूढाः
प्रपद्यन्ते नराधमाः माययापहृतज्ञाना आसुरं भावमास्थिताः चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुनो आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभो तेषां ज्ञानी नित्ययुक्तः एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रियः उदाराः सर्व एवैते ज्ञानी त्वात्मैव मे मतम् आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिम् बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः कामैस्तैस्तैर्हृतज्ञानाः प्रपद्यन्तेऽन्यदेवताः तं तं नियममास्ताय प्रकृत्या नियताः स्वया यो यो वां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्याचलां श्रद्धां तामेव विदधाम्यहम् सादया श्रद्धया युक्तः तस्याराधनमीहते लभते च ततः कामान् ममैव विहितान् हितान् अन्तवत्तु फलं तेषां तद्भवत्यत्यल्पमेधसां देवान् देवयजो यान्ति मदभक्त्या यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मामबुद्धयः परं भावमजानन्तो ममाव्ययमनुत्तमम् नाहं प्रकाशः सर्वस्य योगमाया समावृतः मूढोऽयं नाभिजानाति लोको मामजमव्ययम् वेदाहं समतीतानि वर्तमानानि चार्जुनो भविष्याणि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषसमुत्थेनो द्वन्द्वमोहेन भारतो सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तपो येषां दन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वो मोहनिर्मुक्ता भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रित्य वदन्ति ये ते ब्रह्म तद्विदुः कृष्णम् अध्यात्मं कर्म चाखिलं साधिभूतादिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः सम्पूर्णः। बोलो श्री कृष्णलाल भगवान की जय। ओम श्री गणेशाय नमः। ओम हरये नमः। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगविरध्यानगम्यं वन्दे विष्णुं भुवयरं सर्वलोकैकनाथम्। ॐ नमो भगवते वासुदेवाय। हरये नमः। श्रीमद् भागवत गीता के 8वें अध्याय में अक्षर ब्रह्म योग का वर्णन करते हुए श्री कृष्ण जी कहते हैं, जीव मात्र का
पर समानता की भावना ही अक्षर ब्रह्म योग कहा जाता है। ओम, अ, उ और म यही ब्रह्म है। वर्ण ही ब्रह्म है। वर्णों का समूह ही अक्षर ब्रह्म है। ॐ परमात्मने नमः। अथाष्टमोऽध्यायः। अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञः कथं कोत्रो देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं गेयोऽसि नियतां भुवि। श्रीभगवानुवाच अक्षरं ब्रह्म परं स्वभावो अध्यात्ममुच्यते भूतभावोद्भवकरो विसर्गः कर्मसङ्गितः अधिभूतं चरोभावः पुरुषश्चाधिदैवतम् अधियज्ञोऽहमेवात्रो देहे देहभृताम्बरो अन्तकाले च मामेव स्मरन्मुक्त्वा कलेवरं सः प्रयाति स मदभावं याति नास्त्यत्र संशयः। यं यं वापि स्मरन् भावं त्यज्यन्ते कलेवरं तं तं एवैति कौन्तेयो सदा तद्भावभावितः। तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मय्यर्पितमनो बुद्धिर्मामेवैष्यस्य संशयः। अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन्। कविं पुराणमनुशासितारौ मनोरणीयान् समनुस्मरेद्यः सर्वस्य धारारमचिन्त्यरूपम् आदित्यवर्णं तमसः परस्तात्। प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् सतं परं पुरुषमुपैति दिव्यम्। यदक्षरं वेदविदो वदन्ति विशन्ति यद्यतयो वीतरागाः यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहणेन प्रवक्ष्ये। सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मूर्ध्न्याधायात्मनः प्राणम् आस्थितो योगधारणाम्। ओमित्येकाक्षरं ब्रह्म व्याहृरन्मामनुस्मरन् यः प्रयाति त्यजन् देवं सा याति परमां गतिम्। अनन्यचेता सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थो नित्ययुक्तस्य योगिनः। मामुपेत्य पुनर्जन्म दुःखालयमसामशाश्वतं नाप्नुवन्ति ममात्मानः संसिद्धिं परमां गतिः। आब्रह्मो भुवनान् लोकाः पुनरावर्तिनोऽर्जुनो मामुपेत्य तु कौन्तेयो पुनर्जन्म न विद्यते। सहस्रो युगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः रात्रिं युगसहस्राणां ते होरात्रिविदो जनाः। अव्यक्ताद्व्यक्तयः सर्वाः प्रभवन्त्यहरागमे रात्रागामे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके। भूतग्रामः स एवायं भूत्वा भूत्वा प्रलीयते
रात्रागमे वशः पार्थौ प्रभवत्यः रागमे परस्तस्मात् भावोऽन्यो व्यक्तो व्यक्तात्मसनातनः यः स सर्वेषु भूतेषु नश्यस्तु न विनश्यति अव्यक्तोऽक्षरयुक्तुक्तः तमाहुः परमां गतिं यं प्राप्यो न निवर्तन्ते तद्धाम परमं मम पुरुषः स परः पार्थो भक्त्या लभ्यस्त्वनन्यया यस्यान्तःरस्तानि भूतानि येन सर्वमिदं ततम् यत्र काले त्वनावृत्तिः आवृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभो अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्मविदो जनाः धूमो रात्रिस्तथा कृष्णः षण्मासा दक्षिणायनं तत्र चान्द्रमसं ज्योतिर्योगी प्राप्य निवर्तते शुक्लकृष्णे गतिहेति जगतः शाश्वते मते एकया यात्यनावृत्तिम् अन्यया वर्तते पुनः नैते श्रुति पार्थ जानन् योगी मुह्यति कश्चनो तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुनो वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अत्तेति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्यम् ॐ तत्सद् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोगो नाम अष्टमोऽध्यायः सम्पूर्णः। बोल शिवाल कृष्ण भगवान की जय। ओम श्री गणेशाय नमः। ओम हरये नमः। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगविरध्यानगम्यं वन्दे विष्णुं भुवहेहरं सर्वलोकैकनाथम्। ॐ परमात्मने नमः। श्रीमद् भगवद गीता के 9वें अध्याय में श्री कृष्ण ने गुह्य और योग का वर्णन करते हुए कहा, हे अर्जुन, तत्व ज्ञान की आसक्तियों से युक्त करता है और कर्तापन का त्याग निष्पाप बनाता है। निष्पाप भक्ति ही समर्पण भाव द्वारा भगवत प्राप्ति में सहायक होती है। ईश्वर तत्व का ज्ञान ही हो जाना अर्जुन रहस्यों को जानना है। इन्हीं का ज्ञान ही गुह्य योग है। ओम नमो भगवते वासुदेवाय। अथ नवमोऽध्यायः। श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनुसूनये ज्ञानविज्ञानसहितं यज्ज्ञात्वा मोक्षसे शुभात्। राजविद्या राजगुह्यं पवित्रम् इदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम्। अश्रद्धधाना पुरुषा धर्मस्यास्य परन्तपो अप्राप्यो मां निवर्तन्ते मृत्युसंसारवर्त्मनि। मया तदमिदं सर्वं
जगदव्यक्तमूर्तिना मस्तानि सर्वभूतानि न चाहं तेष्वस्थितः न च मत्स्यास्तानि भूतानि पश्य मे योगमैश्वरम् भूतभृन्नो न भूतस्थो ममात्मा भूतभावनः यथाकाशस्थितो नित्यं वायुः सर्वत्र गो महान् तथा सर्वाणि भूतानि मतस्थानीत्युपधारयो सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम् प्रकृतिं स्वामवष्टभ्यो विसृजामि पुनः पुनः भूतग्राममिमं कृष्णम् अवसं प्रकृतिर्वशात् न च मां तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनो वदासीनम् असक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते सचराचरं हेतुनानेन कौन्तेय जगदभिपरिवर्तते अवजानन्ति मां मूढा मानुषीं तनुमाश्रितं परं भावमजानन्तो मम भूतमहेश्वरम् मोगासा मोगकर्माणो मोगज्ञानाभिचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहनीं श्रिताः महात्मानस्तु मां पार्थो दैवीं प्रकृतिमाश्रिताः भजन्त्योऽनन्यमनसो ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहं क्रतुरहं यज्ञः स्वधामोऽहमौषधम् मन्त्रोऽहमहमेवाभ्यज्यो अहमग्निरहं हुतं पितामहस्य जगतो माता धाता पितामहः वेद्यं पवित्रमोङ्कारं ऋक्सामो जजुरेव च गतिर्भरता प्रभुसाक्षी निवासः शरणं सुहृद् प्रभवः प्रलयः स्थानं निधानं बीजमव्ययम् तपाम्यहमहं वर्षौ निगृहिण्यां युतसृजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुनो त्रैविद्या मां सोमपाः पूतपापा यज्ञैरिङ्का स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोको मसरन्ति दिव्यान् दिवि देवभोगान् ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मरतलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना गतागतं कामकामा लभन्ति अनन्याः चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् येऽप्यन्यदेवता भक्त्या यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेयो यजन्तो विधिपूर्वकम् अहमी सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेनातश्चवन्ति ते यान्ति देवव्रता देवान् पितॄन्यान्ति पितृव्रताः
भूतानि यान्ति भूतेज्या यान्ति मद्याजिनोऽपि माम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्तमुपस्नामि प्रयतात्मनः यदकरोषि यदशनासि यद्जुहोषि ददासि यतो यत्तपस्यसि कौन्तेयो तत्कुरुष्व मदर्पणम् शुभाशुभफलैरेवं भोक्ष्यसे कर्मबन्धनैः सन्न्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि समोऽहं सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम् अपि चेषु सुहृदाचारो भजते मामनन्यभाक् साधुरेव समन्तव्यः सम्यग् विवसितो हि सः क्षिप्रं भवति धर्मात्मा शश्वश्चान्ति निगच्छति कौन्तेयो प्रतिजानीहि न मे भक्तः प्रणश्यति मां हि पार्थ व्यपाश्रित्यो एपिषु पाययोत्तयः स्त्रियो वैश्याः तथा शूद्रा तेऽपि यान्ति परां गतिम् किं पुनर्ब्राह्मणाः पुण्या भक्त्या राजर्षयस्तथा अनित्योमशुभं लोकम् इमं प्राप्य भजस्व माम् मन्मना भव मदभक्तो मद्याजी मां नमस्कुरु मामे वैष्यसि युक्त्वैवम् आत्मानं मत्परायणः। ॐ तत्सद् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्या राजगुह्ययोगो नाम नवमोऽध्यायः पूर्णः। ॐ हरये नमः।